श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि। विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि। विममेरजागंसि यो अस्कभायदुत्तरगं सधस्थम्। विममेरजागंसि यो अस्कभायदुत्तरगं सधस्थम्। विममेरजागंसि यो अस्कभायदुत्तरगं सधस्थम्। विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि। विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि। विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि। विष्णोः पृष्ठमसि विष्णोश्नप्त्रेस्थो विष्णोस्योरसि। विष्णोः पृष्ठमसि विष्णोश्नप्त्रेस्थो विष्णोस्योरसि। विष्णोः पृष्ठमसि विष्णोश्नप्त्रेस्थो विष्णोस्योरसि। विष्णोध्रुवमसि वैष्णवमसि विष्णवे त्वा। विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। तदस्य प्रियमभिपाथो अस्याम्। तदस्य प्रियमभिपाथो अस्याम्। तदस्य प्रियमभिपाथो अस्याम्। नरो यत्र देवयवो मदन्ति। नरो यत्र देवयवो मदन्ति। नरो यत्र देवयवो मदन्ति। उरुक्रमस्य स हि बन्धुरित्था। उरुक्रमस्य स हि बन्धुरित्था। उरुक्रमस्य स हि बन्धुरित्था। विष्णोः पदे परमे मध्व उत्सः। विष्णोः पदे परमे मध्व उत्सः। विष्णोः पदे परमे मध्व उत्सः। प्रतद्विष्णुस्तवते वीर्याय। प्रतद्विष्णुस्तवते वीर्याय। प्रतद्विष्णुस्तवते वीर्याय। मृगो न भीमः कुचरो गिरिष्ठाः। मृगो न भीमः कुचरो गिरिष्ठाः। मृगो न भीमः कुचरो गिरिष्ठाः। यस्योरुषु त्रिषु विक्रमणेषु। यस्योरुषु त्रिषु विक्रमणेषु। यस्योरुषु त्रिषु विक्रमणेषु। अधिक्षियन्ति भुवनानि विश्वा। अधिक्षियन्ति भुवनानि विश्वा। अधिक्षियन्ति भुवनानि विश्वा। परो मात्रया तनुवावृधाना। परो मात्रया तनुवावृधान। परो मात्रया तनुवावृधान। न ते महित्वमन्वश्नुवन्ति। न ते महित्वमन्वश्नुवन्ति। न ते महित्वमन्वश्नुवन्ति। उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वम्। उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वम्। उभे ते विद्मरजसे पृथिव्या विष्णो देवत्वम्। परमस्य वित्से। परमस्य वित्से। परमस्य वित्से। विचक्रमे पृथिवी मेष एताम्। विचक्रमे पृथिवी मेषयेताम्। विचक्रमे पृथिवी मेषयेताम्। क्षेत्राय विष्णुर्मनुषे दशस्यन्। क्षेत्राय विष्णुर्मनुषे दशस्यन्। क्षेत्राय विष्णुर्मनुषे दशस्यन्। ध्रुवासो अस्य कीरयोजनासः। ध्रुवासो अस्य कीरयोजनासः। ध्रुवासो अस्य कीरयोजनासः। उरुक्षितिगं सुजनिमाचकार। उरुक्षितिगं सुजनिमाचकार। उरुक्षितिगं सुजनिमाचकार। त्रिर्देवः पृथिवी मेष एताम्।
त्रिर्देवः पृथिवीमेष एताम् त्रिर्देवः पृथिवीमेष एताम् विचक्रमे शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा विचक्रमे शतर्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् प्रविष्णुरस्तु तव सस्तवीयान् प्रविष्णुरस्तु तव सस्तवीयान् द्वेषगृह्यस्य स्थविरस्य नाम द्वेषगृह्यस्य स्थविरस्य नाम द्वेषगृह्यस्य स्थविरस्य नाम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः पृथिव्या सप्तधामभिः पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागं सुरे समूढमस्य पागुं सुरे समूढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा पदाभ्यः त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् ततो धर्माणि धारयन् ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा इन्द्रस्य युज्यः सखा इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततम् दिवीव चक्षुरा ततम् दिवीव चक्षुरा ततम् तद्विप्रासो विपन्यवो जागृवागं सस्समिन्धते तद्विप्रासो विपन्यवो जागृवागं सस्समिन्धते तद्विप्रासो विपन्यवो जागृवागं सस्समिन्धते विष्णोर्यत्परमं पदम् विष्णोर्यत्परमं पदम् विष्णोर्यत्परमं पदम् पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति पर्याप्त्या अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयते सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयते सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयते हरिः ॐ हरिः ॐ हरिः ॐ